देव जगन्नाथा पुण्यश्रवण कीर्तना सप्ताह श्रवणं देवा सकलं कुरु सर्वथा संसार सागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं धर भवान्नवात् श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि दोषि मया नाथ भवसागरे मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव शुकरूप प्रबोधज्ञा सर्वशास्त्र विशारदा कथा प्रकाशेने ज्ञानं व्यपोहये। जन्माद्यश्चेतोन्मयादितरतश्चाप्तेष्वभिज्ञस्वराट् तेने ब्रह्मसुताय आदिकवये मुह्यन्ति यत्सूरयः। कृष्णश्रेयांसि वदन्ति कृष्णश्रेयांसि बहूनि ब्रह्मवादिनः तेषां विकल्पप्राधान्यं कुताहो एकमुच्यता भवता उदाहृतस्वामिन्ने भक्तियोगो अनपेक्षितः यस्य सर्वतः संगं येन त्वयि आविशेय मनः। श्रीभगवानुवाच कालेन नष्टा प्रलये वाणीयं वेदसंहिता मयादौ ब्रह्मणे प्रोक्ता धर्मो यस्यां नतः तेन प्रोक्ता च पुत्राय मनने पूर्वजाय सा ततो भृग्वादयो गण्डन् सप्त ब्रह्ममहर्षयः तेभ्यः पितृभ्यस्तत्पुत्रा देवदानवगुह्यकाः मनुष्याः सिद्धगन्धर्वाः च विद्याधरचारणाः किं देवाः किन्नरा नागाः रक्षः किं पुरुषादयः बह्व्यस्तेषां प्रकृतयः रजः सप्ततमो भुवः याभिर्भूतानि भिद्यन्ते भूतानां मतयस्तथा यथा प्रकृति सर्वेषां चित्रापातस्रवन्ति एवं प्रकृतिवैचित्र्यात् भिद्यन्ते मतयो नृणां पारम्पर्येण केषाञ्चित् पाखण्डमतयो परे मन्माया मोहितधियः
पुरुषाः पुरुषर्षभ श्रेयो वदन्ति अनेकान्तं यथा कर्म यथा रुचि धर्ममेके यशश्चान्ये कामं सत्यं दमं शमम् अन्ये वदन्ति स्वार्थं वा ऐश्वर्यं त्यागभोजनं केचित् यज्ञतपोदानं व्रतानि नियमान् यमान् अत्यन्तवन्त एवैषां लोकः कर्मविनिर्मिताः दुःखोदर्काः तमोनिष्ठाः शुद्रान्ताः मय्यर्पितात्मनः सभ्यनिरपेक्षस्य सर्वदा मयात्मना सुखं यत्तते कुतः स्यात् विषयात्मना अकिञ्चनस्य दान्तस्य शान्तस्य समचेतसः मया सन्तुष्टमनसः सर्वा सुखमया दिशः न पारमेष्ठ्यं न महेन्द्रदिष्ट्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिः न पुनर्भवं वा मय्यर्पितात्मा इच्छति मद्विनान्यते मय्यर्पितात्मा इच्छति मद्विना अन्यते न तथा मे प्रियतमः आप्तयोनिः न शङ्करः न च सङ्कर्षणो न श्रीः नैवात्मा च यथा भवामि न तथा मे प्रियतमः आत्मयोनिः न शङ्करः न च सङ्कर्षणो न श्रीः नैवात्मा च यथा भवामि निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनम् अनुव्रजाम्यहं नित्यं पूयेयेति अन्ध्रिरेर्भिः निष्किञ्चनाः मय्यनुरक्तचेतसः शान्तः महान्तः अखिलजीववत्सलाः कामैरनालब्धधियो जुषन्ति यते तन्नैरपेक्षं न विदुः सुखं मम पाद्यमानोऽपि मद्भक्तः विषयैः अजितेन्द्रियः प्रायप्रगल्भया भक्त्या विषयैः नाभिभूयते यताग्नि सुसमृद्धार्चिः करोत्येधांसि भस्मसाते तथा मद्विषया भक्तिः उद्धव येनांसि कृष्णजः न साधयति मां योगः न साङ्ख्यं धर्मबुद्धव न स्वाध्यायस्तपस्त्यागो यथा भक्तिः ममोर्जिता भक्त्यागमेकया ग्राह्यः श्रद्धयात्मा प्रियस्ततां भक्त्यागमेकया ग्राह्यः श्रद्धयात्मा प्रियस्ततां भक्तिः पुनातिमन्निष्ठा स्वपाकानपि सम्भवाति धर्मसत्यदयोपेतः या वा तपसान्विता तद्भक्त्यापेतमात्मानं न सम्यक् प्रपुनातिः कथं विना रोमहर्षं द्रवता चेतसा विना विना आनन्दाश्रुकलया शुद्धि भक्ता विनाशयः वाग्गद्गदा द्रवते यस्य चित्तं रुदत्यभीक्ष्णम् असति क्वचिच्च विलज्ज उद्गायति नृत्यते च मद्भक्तियुक्तो भुवनं पुनाति वाग्गद्गदा द्रवते यस्य चित्तं रुदत्यभीक्ष्णं द्रवति क्वचिच्च विलज्ज उद्गायति नृत्यते च मद्भक्तियुक्तो भुवनं पुनाति यताग्निना हेम अलं जहाति स्वातं पुनस्त्वं भजते च रूपम् आत्मा च कर्मानुशयं विधूये तद्भक्तियोगेन भजत्यसो मां यथा यथात्मा परिवृज्यते सो तत्पुण्यगाथाश्रवणाभिधानैः तथा तथा पश्यति वस्तु सूक्ष्मं चक्षुः यथैव अञ्जनसंप्रयुक्तं विषयान् ध्यायतश्चित्तं विषयेषु विषज्यते मामनुस्मरतश्चित्तं मय्येव प्रविलीयते तस्मात् असदभिज्ञानं यथा स्वप्नमनोरथं हित्वा मयि समाधत्स्व मनो मद्भावभावितं श्रीणां श्रीसङ्गिनां सङ्गं त्यक्त्वा दूरतात्मवाणी क्षेमे विविक्ते आसीनः चिन्तयेन्माम् अतन्त्रितः பக்தி பண்ணச்சே சொல்கிறான் அத்தந்திர சோம்பல் கூடாதான் பக்தியில் சோம்பல் கூடாது चिन्तयेन्माम् अतन्दितः न तस्य भवेत् क्लेशः बन्धश्च अन्यप्रसङ्गतः दोषित्सङ्गात् यथा पुंसः यथा सङ्गिसङ्गतः उवाच
यथा त्वामरविन्दाक्षे यादृशं वा यदात्मकम् यथा त्वामरविन्दाक्षा यादृशं वा यदात्मकं ध्यायेन् मुमुक्षुः एतन्मे ध्यानं त्वं पुनर्गति भगवानुवाच समासनासीनः समकायो यथा सुखम् अस्तौ उत्सङ्ग आदाये स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गं पूरकुम्भकरेचकैः विपर्ययेनापि शनैः यसेति हृदि अविच्छिन्नमोङ्कारं घट्टानादं विसुप्नवति प्राणेनोदीय तद्गाते पुनः संवेशयेत्करम् एवं प्रणवसंयुक्तं प्राणमेव समभ्यसेति दशकृत्वस्त्रिशमणम् आसादर्वाज्जितानिलः हृत्पुण्डरीकमन्तस्थम् ऊर्ध्वनालमधूमितं ध्यात्वा ऊर्ध्वमुखमुन्निद्रम् अष्टपत्रं सकर्णिकम् कर्णिकायां यसित् सूर्यसूमाग्नीनुत्तरोत्तरं कन्निमध्ये स्मरेत् रूपं अमीतत् ध्यानमङ्करं समं प्रशान्तं सुमुखं दीर्घचारुचतुर्भुजं सुचारुसुन्दरग्रीवं सुकपोलं शुचिस्मितं समानकर्णविन्यस्तस्फुरन्मकरकुण्डलं हेमाम्बरं घनश्यामं श्रीवत्सश्रीनिकेतनं शङ्खचक्रगदा पद्मवनमाला विभूषितं नूपुरैः विलसत्पादं कौस्तुभप्रभयायुतं विमत्किरीटकटककटिसूत्राङ्गदायुतं सर्वाङ्गसुन्दरं हृद्यं प्रसादसुमुखे क्षणं सुकुमारम् अभिध्यायेत् सर्वांगेषु मनोधदति इन्द्रियाणि इन्द्रियार्तिभ्यः मनसा कृष्यतन्मनः बुद्ध्या सारथिना धीरः प्रणयेन्मयि सर्वतः तत्सर्वव्यापकं चित्तम् आकृष्ये एकत्र धारयेति नान्यानि चिन्तयेत् भूयः सुस्मितं भावयेन्मुखं तत्र लब्धपदं चित्तम् आकृष्य व्योम्निता धारयेत् तच्चत्यक्ता मदारोहः न किञ्चिदपि चिन्तयेत् एवं समाहितमतिः मामेवे आत्मानमात्मनि विचष्टे मयि सर्वात्मन् ज्योतिर्ज्योतिषि संयुतं ध्यानेन इत्थं सुतीव्रेण युज्यतो योगिनो मनः संयास्यति आशु निर्वाणं द्रव्ये ज्ञाने या नमः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे चतुर्दशोऽध्यायः। श्रीहरे नमः। श्रीहरे नमः। हरे नमः। गोपिका जीवनस्मरणं गोविन्द चन्द्रमावृन्दं समर्पस्मृतिविघ्नेश्वरैः तेजः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यां सन्नविदुःसुरासुरगणा देवाय तस्मै नमः। पृष्ठे भ्राम्यदमन्दमन्दरगिरिग्रामग्रकण्डूयनाथि निद्रावुत्तमटाकृते भगवतः श्वासानिरात्मन्तु वः तत्संस्कारकलानुवर्तनवशास्तेलानिधेनाम्बसां यातायातमतन्त्रितं जलनिधेः आद्याभिशां यदि प्राणसंख्यासम्भूतिम् अस्य वाक्यप्रयोजने दानं दानस्य पातादेश्चे बोधते रामं दशसहस्राणि पात्रं पञ्चोनषष्टिजे श्रीवैष्णवं त्रयोविंशति चतुर्विंशतिशैवकं दशाष्टौ श्रीभागवतं नारदं पञ्चविंशतिः आर्कण्डं नवमान्नं च दशपञ्चचतुष्टरं तदुद्दश भविष्यं स्याति तथा पञ्चशतानि च दशाष्टौ ब्रह्मवैवर्तं लिङ्गमेकादशैवतु चतुर्विंशतिमाला एकाशीतिसहस्रकं कान्तं शतं तथाशैकं पावनं कीर्तितं पौर्णं सप्तदशाख्यातम् हास्यं तत्तु चतुर्दशे एकोनविंशत्सौवर्णं ब्रह्माण्डं द्वादशैवतु एवं पुराणसन्दोहः चतुर्लक्षवृतावृतः तत्र अष्टादशसहस्रं श्रीभागवतमिष्यते इदं भगवता पूर्वं ब्रह्मणेनाभिपङ्कजे स्थिताय भवगीताय कारुण्यातिं सम्प्रकाशितम् आदिमध्यावसानेषु वैराग्याज्ञानसंयुतं
कलिजीला कथामृतामृतान्निवत्सुरम् सर्ववेदान्तसारं यति ब्रह्मात्मैकत्वलक्षणं तद्वद्विनीयं तन्निष्ठं कैवल्यैकप्रयोजनं प्रोक्तपद्यां पौर्णमास्यां हेमसिंहसमन्वितं तदापि यो भागवतं तयाति परमागतिं गायन्ते तावदन्याय पुराणानि सताङ्कणि यावन्नश्यते साक्षाति श्रीमद्भागवतं परं सर्ववेदान्तसारं हि श्रीभागवतमिष्यते सर्ववेदान्तसारं हि श्रीभागवतमिष्यते तद्दशामृततृप्तस्य नान्यस्यात् क्वचित् निम्नगानां यथा गङ्गा देवानामच्युतो यथा वैष्णवानां यथा शम्भुः पुराणानामिदं तथा क्षेत्राणां चैव सर्वेषां तथा काशीप्यनुत्तमा तथा पुराणपुराणानां श्रीमद्भागवतं सिद्धाः श्रीमद्भागवतं पुराणमबलं यद्वैष्णवानां प्रियं यस्मिन्पारमहंस्यमेकमबलं ज्ञानं परं दीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् विपठन् विचारणपरो भक्त्या विमुच्यन्नरः तस्मै येन विभासितोऽयमतुलः ज्ञानप्रदीपः तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मनाथ भगवत्पादाय कारुण्यतः तच्छुद्धं विमलं विशोकम् अमृतं सत्यं परं धीमहि तच्छुद्धं विमलं विशोकमृतं सत्यं परं धीमहि नमस्ते भगवते वासुदेवाय साक्षिणे जयनमस्कृपयाकस्मै वाचतर्षे मुमुक्षवे योगिनिद्राय नमस्तस्मै शुभाय संसारसर्पदष्टं योगः विष्णुरातमोमुखते योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं विष्णुरातमोमुखते भवे भवे यथा भक्तिः पादयोस्तवजायते तथा पुरुषदेवेश नातस्तं नो यतः प्रभो भवे भवे यथा भक्तिः पादयोस्तवजायते तथा पुरुषदेवेश नातः तं नो यतः प्रभो नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तन्नमामि हरिं परम् नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तन्नमामि हरिं परं तं नमामि हरिं परं तन्नमामि हरिं परम् इति श्रीमद्भागवते महापुराणे वैयासिक्यां षादशताकस्यां पारमहंस्यां संहितायां द्वादशस्कन्धे त्रयोदशोऽध्यायः हरे नमः हरे नमः हरे नमः सत्य मांगो देवा जय जय भागवत जय जय राधा कृष्ण स्वरूपा जय जय भागवत देवा जय जय भागवत पटुतर मरुभूमौ चलतां पति पति परिपदतां प्रतिपदललितं त्वां त्यक्त्वा परमसुखं तुरः देवा जय जय भागवत परमपदे भगवान् भक्त परिपालन गुणवान् कमलभवाय कृपया त्वां निज कमलमुखेन ददौ देवा जय जय भागवत नवनवरसभरितं दिव्यं नारायणमुखगलितं नलिनासनदेव प्रददौ नारदमुनये त्वां देवा जय जय भागवत
आलोक्य किल शास्त्रं भगवान् अनवाप्य मनःशान्तिम् आस्वाद्यातुलरसं ते शाश्वतमानन्दमापरम् देवा जय जय भागवते निगमान्ततरोर्गणितं मधुरं निरवध्यपदललितम् नित्यं पिबति त्वां देवा जय जय भागवते कलिमलहरणं त्वां श्रुत्वा कैवल्यसुखप्रदम् कृष्णप्रेमनिमग्नो राजा कृष्णपदाम्बुजमाप देवा जय जय भागवते जय जय भागवते देवा जय जय भागवते जय जय राधा कृष्ण स्वरूपा जय जय भागवते देवा जय जय भागवते जय जय भागवते देवा जय जय भागवते जय जय राधा कृष्ण स्वरूपा जय जय भागवते देवा जय जय भागवते அந்த ரெண்டு குழந்தைகளை சேர்த்து எடுக்க போட்டோ இந்த ரெண்டு குழந்தைகளை எடுக்க விடுங்க போட்டோ கொட்டி பண்ணா மங்களம் மம்மி நீங்க நான் அது வாழ்த்ததே கிடையாது. जय जय भागवते देवा जय जय भागवते जय जय राधा जय जय भागवते देवा जय जय भागवते श्री रामचंद्र ने जय मंगलम दिव्यमोद शुभ मंगलम அவ குட்டி ஒரு பாட்டு பாடுறா கேளுங்க பாட்டு பாடு பாடுக்கண்ணா குட்டி பாடு சொல்லு பாடு சத்யா கொஞ்சம் நீங்க எடுத்து கொடுங்க அவ பாடுவா மங்களம் கோபால் லாஸ்ட் வரைக்கும் பாடுறேன்னா அம்மாக்கு நீ பாடணும் நானே பாடினா பாடுவா क्षीराणि केचने प्रदाय च पुनस्तानि दर्शितानि
विद्यते परितूले इमां गायते तस्मात्तदगमुच्यते आपो भद्रा जगमिदावारग्ने लोको विप्रत्याभिस्वाहा श्रीस्वागतो मनुजावरन्दमाः प्राणेन सकवत्सला जगन्ने आदित्यस्यां विधवाधर्मोऽम्यामां घोषो गच्छति वाग्मानसा अन्ये प्रेजानो नदस्ततविहिरण्यवर्णाचवै यदा वः आमोरिष्टामयो भवस्वानुभूयेतसाधन हरेणाय विश्वदे योगशिवतमोरदस्तस्य भार्यते हनास्तनेव मातरः तस्मारङ्गमाभवयस्क्रियाय जन्मतः लाभो जनयताजनः विक्रयस्वान्तरिक्षयतस्वृजा सम्भवब्रह्मवश्चरमजिब्रह्मणा यत्त्वा क्षणानि होतु मे जिया मोदिते
स्वागदेवायामं वायामं वायुभ्यास्यन्नेत्युत्तरेणाग्नेत्रं परित्यजोदिदाक्षिणायन प्राणान् सङ्कर्षयन्ये विक्रियामुप्यन्ते नान्ययान् निवपतेन तान् गृह्णादियान्न निवपतेन विजयतेन तान् स्वर्गाय वायेतानि लोकाय भूयन्ते यद्वे सज्जनानि द्वाभ्यां कारिणवन्ते योदिज्यवान्तिकमानप्रवेशित्याहाग्नेयेन्द्रयोगन्तरिक्षदेवाक्रमदाहुनीये योस्वर्गमेवैनं लोकङ्गमेव देवास्मे स्वर्गं लोकं यतो रक्षाकस्य दिघागं सन्देतो मे नराज्ञारक्षाकस्य हत्यात्तमात्मानं कृत्वा वर्गं लोकमायन्दर्गरामनुमलाभायात्तस्वमो भवत्कचवै सज्जनानि योधिरक्षदावहत्यै प्रजापति
अक्षरा गायत्री तेजो गायत्री गायत्री यज्ञमुखं वेद दैव गायत्री यज्ञमुखेन संविदः कवितार्किकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा कृते विधिविधसपर्यां वीतदोषानुशङ्काम् उपजिततरधान्याम् उत्सवैर्यानवर्षाम् स्वयमुपसिनु नित्यं रङ्गकामन् स्वरक्षाम् सविधविमलपक्षां शाश्वतीं रङ्गलक्ष्मीं रसमितकलिदोषां प्राच्यभोगानुबन्धां समुदितगुणजातां सम्यगाचारयुक्तां सृजनपकुमान्यां श्रेयसीं वेङ्कटाग्रौ श्रियमुपसिनु नित्यं श्रीनिवासत्वमेव परदविरसयत्वं वारिदाशेषदोषां पुनरुपसितपुण्यां भूषितां पुण्यकोट्या चिदमुदितमनोवेक्तावगे नित्यसेव्याम् हरयुगयोहां हसितां समृद्धिं नवनवबभूवां नादनारायणत्वं विरसयदुरितौकैतामनाक्रादगन्धां सकलसुलभदास्यै सद्भिरव्यक्तनीयां यतिपरिमृढकृत्यां यादवाग्रे समृद्धिं श्रीरङ्गद्विरलविशान्तिपूर्वकेषु स्थानेषु स्थिरविभवा भवत्सपर्या हारल्पं वरदविनूतवैरिवर्षा भूयस्य भवदनुगं वयैव भूयात् कल्याणमावगतु रात्रयुगं स्वधर्मं प्रज्ञापयन् प्रणिधिकेषु नराधिकेषु आद्यं तमप्यधिगतोरथमष्टचक्रं बन्धुः सदां वतरिहासमतापसोनः सन्दः श्रीरङ्गवृद्धिगशरणप्राणशेखराः जयन्ती भुवनत्राण पदपङ्कजरेणवः सन्दः श्रीरङ्गवृद्धिगशरणत्राणशेखराः जयन्ती भुवनत्राण पदपङ्कजरेणवः नरकाय परं नमोऽस्तु तस्मै प्रणमोदाहरणाय भक्तिवाजां यदुपद्यमशेषतः पृथिव्या प्रतियो राघव पादुका प्रभावः नरकाय परं नमोऽस्तु तस्मै प्रणमोदाहरणाय भक्तिवाजां यदुपद्यमशेषतः पृथिव्या प्रतियो राघव पादुका प्रभावः भक्तानां यत्र नित्यानामुक्तानां ईश्वरस्य च प्रत्यक्षं शेषितं सामे सिद्धपादुका भक्तानां यत्र नित्यानां मुक्तानां ईश्वरस्य च प्रत्यक्षं शेषित्वं सामे सिद्धपादुका वरङ्गदुरीन पादरज्ञे विमलामौलिवर्धनिर्विवादी सुखैर्वैराविलावर्गैः समये संग्रमेव साधुकृत्या शरणागत सस्यमालिनीयं तव मुक्तामणिरश्मिनित्यलोकैः रङ्गदुरीन पादरक्षे जगती नित्यमदैव मातृकाभू अतिविष्णुपदं परिस्फुरन्ति तव मुक्तामणि निर्मलप्रकाशा हरिपुष्यति मङ्गलानि पुंसां प्रतिभजन्नकरेव पादुके त्वं निखिलानवमौक्तिकावलि स्वाम् अभिगत्काञ्चन पादुके मुरारे प्रतिमा चन्द्रपरम्बरे भवानी समदामुपैति बहुशापि सदा परीयमौक्तिकमहच्चुरिता हरिपादुके हरिपदोद्भवया कनकाबकासुरपुरापरया कनकरङ्गरङ्गरमणीय पादुके विमला समुद्रवति मौक्तिकावली नरनारविन्दरचन्द्रमण्डल प्रणयोपयात नवतारकारुषे
चूडवकुलेन लालिता चारुमौक्तिकमयूखपाण्डरा रङ्गनाथपदपद्मसङ्गिनी रक्षसे सुरतुनीव पादुके ये भजन्ति भवतीं कवैपदे मौक्तिकस्तुतिविकल्पगङ्गया अर्चयन्ति मधुवैः पादुके मौलिचन्द्रसकलस्य चन्द्रिका मुक्तामयोगैः यदां त्वदीयैः आपूरयेषं विवर्तिरङ्गे स्वरपादरके देवो महान् दर्शितसन्नयत्वामौक्तिकरश्मिजालैः अतस्य गोत्री भवति मुरारे भगवतिरेको विनमामुदानां पुंसां सागरबोधप्रदाने रङ्गे सपादकृपन्नमोगां रत्नानुविद्यैर्भद्रां शिरोभि मुक्तावतारां मणिपादुके मूर्तिं भुजङ्गाधिपदे प्रदीपः मुकुन्दपादावलिमौक्तिकैस्ते दोषाभयं विश्वमिदं दिवाभिः परिमाणिकानां सजन्मुखेन व्यापो तदा मञ्जरिवत्प्रकोदावानां विशुद्धिं दासव्यवायं च विगन्वति त्वम् आयुर्जमापादयति स्वकीयैः मुक्तावरे मानवपादुकेन अभयनिवादावलिमौक्तिकानां कीर्णामुदप्रैरणप्ररोदैः नाथोपदावलं विदिनं पुरारे अपरपुरामङ्कुरपालिकां वां सद्धरेणुं सकलस्य जन्तोः रङ्गे शयानस्य परावणित्वां लावण्य सिन्धो सविरे निषण्णा हरिस्फुरन्मौलिकचारदृश्यां प्रसूतिभिन्नां प्रदयन्ति युक्ते अभयनिरङ्गे सर्वादरके मुक्ताफलानि वैविस्तराणि येनैव कल्पान्तरतारकाणां भूतानि बीजानि जगद्विधात्रा रम्यमाणमभवत्क्षणमन्तरिक्षं मायाविना भगवतामणिपादरक्षे रक्षाविदौ भगवता जनो नियुक्ता दर्शयते प्रभूतं मुक्तामयोगनिकरेण विदुर्वरेण प्रतिपद्यमाने श्रीरङ्गचन्द्रमसि संवृतमौलिकश्री अङ्गीकरोति चरणामणिकाभ्याम् उद्विद्यमानभूदेव कुमुद्वती त्वं रयन्तरण्यकलवर्णसुधायुधेन ज्योत्स्नाविकल्पितरुचामणिपादुके त्वं मुक्तामयी मुरविकैङ्करिसरोजभाजां वर्णेन ते शमयसीव सदामवर्णं वैकुण्ठवादनगवासरेव नित्यं पादावली प्रसुवलेखमौक्तिकानि अच्छिन्नतापशमनाय समाश्रितानाम् आलोकमण्डलविजातमृतप्रभावं रामानुवृत्तिजले वरदस्य मौलौ रङ्गाधिराजपदपङ्कजरक्षणीत्वम् एकादपत्रितजगत्कृतयामदीयं मुक्तामुवे कृतवदेन भवानभद्रं माधवाणीश्वरमयोगमधुप्रभावा मुक्तावलीश्वरनिमौक्तिरमक्षदिस्ते गूढस्य रङ्गपरिपालसरोजमध्ये रेखात्मनस्मृतिरोरिव पुष्पवर्धिः आम्रेडितैपदनके दुर्गामनोज्ञैः मुक्तामुखे पुरपितो मणिपादुके त्वं स्वाभाविकीं सकलचन्दुष्टाभौमे प्रायप्रदत्तिमवलां प्रकटीकरोषि श्रीममङ्गमलिनं हृदयमदीयं नादस्य रङ्गवसगे अयोनिशो नादस्तवैव सकला मणिपादरक्षे मुक्तां समस्फटिकसौरसुरां नयन्ति श्यामादनोर्भगवतः प्रतिबन्धकारा त्वं चन्द्रिका विबलमौक्तिकदर्शनीया कामेतदेतदुभयं मणिपादरक्षे बोधं क्षणानैति बुद्धिमुहूर्तदीनारङ्गसमये मुक्तां सुवेवरविदोरकरस्मिमन्यैः मुक्ताकलेषु लीलाकृतवेश्वराणां तीर्थोदकैः नयतीव परापिनसारङ्गे सपादचक्षुर्गदामेवं सम्प्राप्य सिद्धपुटिकायिवदावनीनाः मणिपादरक्षे सञ्जीवनाय जगदां प्रभवन्ति मुक्ताः प्रत्युत्तमौक्तिकविषेण विकेतमुपा रङ्गेश्वरस्य नीलं वैराशिवारङ्गस्थलीव ललिता मणिपादुके त्वं मन्ये मुकुन्दचरणावलिमौलिदेशे विन्यस्य देवि भवतीं विरलस्य शम्भो
वयन्यधिकृता प्रतिपन्नदानं सूडातुकारकिरणं तव मुक्तिलौकैः आत्मावले विवरतर्माचरन्ति मुक्तामयो जगगहे पुरतोऽपि नैर्नैः अन्दानि काञ्चनकलामणिपद्मिनीना मन्ये विनेक्षिपतिमन्दिरकीर्तिकासु आचार्यमुनमणिपादरक्षे चन्द्रस्य वारिसगजस्य वृत्ति नाथे मुकुन्दपदयोरणवायीकां योजनासमाद्रविमौक्तिरपन्कुलक्ष्या ये नाम देवी भवति विदयावनमरैः पूर्वं सयन्ति कृतिनक्षणमुत्तमाङ्गैः नीर्दन्तिरङ्गरुपदे मणिपादरक्षे कर्मौक्तिकौ वनेदाविगते शुद्धिम् अणुशिरलिवानाम् अङ्गुलीपल्लवानाम् चरितमुकुटशोभै देवी मुक्ताबलैस्त्वं प्रकटयति जनानां पादुके रङ्गपत्तुको पदसरसिजरेव पाञ्चजन्यप्रसूतिम् वैविधनवेलाभिषेकस्य विष्णोः पदसरसिजमापि भावनी देवी नूनम् जननकमेलग्नां जाह्नवीतापगानां भगवतिशरणरक्षे वासनां मौक्तिकानां मधुरिवरवेलैरविन्दो सर्वदैः नतुरगगनपूरा पादुके संस्कृतानां कलिकरुषमतेजं धारयन्ति प्रभावेन मन्ये ललितनटयोग्यं रङ्गभासीन् मुरारे कासमुन्मूलयन्ति त्रिभुवनमहनीयां बाहुवासिद्यनूनं ननगरिजगाये पादुके रङ्गपत्तुको चरणनगमणीनां तन्निधौ मौक्तिकानि पूर्णमिदमशेषं विप्रतो रङ्गपत्तुको पदकमलितं ते पादुके धारयन्त्याः रङ्गकरणकेला संस्कृतानां भजन्ति रङ्गनलगणकानां सम्पदौ मौक्तिकानि पादुके रङ्गपत्तुको ज्योतिषां मौक्तिकानां चन्दोगो तमेति परितापं शाश्वती चन्द्रिकेयं दिव्यं धाम स्थिरमयं देवी पक्षामणीना मध्ये कचिद्भवति पादुके तावकाना यस्तो नित्यं निजगुणगणं व्यक्तिहेतोपपद्या आत्मज्योतिषमिदकमतां योगिनामन्तरात्मा ते नित्यं स्थिरपरिणतां देवी विष्णोपदेत्वा आसानीं तामनिषकिमतां पादुके तर्पयामि आलोकैर्भुवनमखिलं दीपवत्याप्यकामं मौक्तासुद्धिं यदुपदर्णां प्रतीत्रासकीनागारणकमलं पादुके भक्तिवाजां प्रत्यादेष्टं किलपीडिनां प्रापितां मौलिभागां देवेन त्वं दशसहस्रा नन्दिराजस्य दर्शे मूर्तिर्यस्ता मुखपटरुचिं मौक्तिकानां प्रभागिरे हरिवाजिने प्रतुलमौक्तिकरत्नौवः प्रसगतमन्यसिन्धुलगती सकधर्मचराः अनवधरामरं विदधते कथमं वसदा प्रणतसुरेन्द्रमौलिपरिदं करणाकिरणाः वन्दे गच्छामि सर्वगत्रायि निगदा मुहुर्गङ्गामन्यां शरदिजवतामणिकरः उदारं गर्भुम्बत्तलमण्डलं सिञ्जति यदा निरालम्बोदरकलपचुण्डालशृङ्गः कुन्दमदरक्षणी प्रगुणदीर्घयस्तावकाः शरण्यं निर्जलं कविमौक्तिकग्रन्थयः मनाकविमनीषणो यदनुषङ्गिनस्तक्षणात् चरामरणतन्दुरं जगति गन्धतापत्रयं देवश्रीवदलाक्षयादिजगिदस्विषयपुमण्ये गौरीवादसरोजयावगलनी मूले समारक्ष्यते तं जल्पति दुर्मदाङ्गुरविषशुद्धान्तजेडीचने प्रायत्वं मणिपादुके प्रकसिता मुक्तामयोगज्जला रङ्गे सकरणरक्षाः सा मे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिकप्रभाभिः श्रेयस्त्रीमविवसङ्ख्यते